पर्यावरणम् अस्माकं जीवनस्य आधारः अस्ति। वृक्षाः, नद्यः, पर्वताः, वायुः, पशवः च पर्यावरणस्य मुख्याः भागाः सन्ति। शुद्धवायुः, शुद्धजलं, हरितप्रकृतिः च अस्माभ्यं स्वस्थजीवनं ददाति। अधुना मानवस्य केचन क्रियाकलापाः पर्यावरणस्य हानिं कुर्वन्ति। वृक्षकटनं, जलप्रदूषणं, वायुप्रदूषणम् इत्यादयः समस्याः वर्धन्ते। अतः पर्यावरणस्य रक्षणाय सर्वैः प्रयत्नः करणीयः। वयम् अधिकान् वृक्षान् रोपयामः, जलस्य संरक्षणं कुर्मः, प्लास्टिकस्य उपयोगं न्यूनं कुर्मः, स्वच्छतां च पालयामः। प्रकृतिः अस्माकं माता अस्ति। तस्याः संरक्षणम् अस्माकं महान् धर्मः अस्ति। यदि वयम् अद्य पर्यावरणं रक्षामः तर्हि भविष्यत्पीढिभ्यः सुन्दरं, सुरक्षितं च जीवनं दातुं शक्नुमः। अतः सर्वैः मिलित्वा पर्यावरणसंरक्षणं करणीयम्। धन्यवादः।